हरिः ओं, नमस्सर्वेभ्यः। अद्य नवदशोत्तरद्विसहस्रतमवर्षस्य एप्रिल् मासस्य पञ्चदशे दिनाङ्के गीतासोपानद्वितीयभागस्य सप्तत्रिंशत्तमी कक्षार्थं सर्वेभ्यः स्वागतम्। अत्र गतकक्षायाः पुनर्स्मरणम्। अत्र गतकक्षायां वयं लोट् लकारं वयम् अधीतवन्तः। तत्र वयं पुनः अत्र इदानीं कर्मणि प्रकरणे वयं स्मः। अत्र अस्मिन् कर्मणि भावे प्रयोगयोः लोट्लकाररूपाणि कथं भवन्ति, पुनः तेषां प्रयोगः कथं कर्तव्यः इत्येव वयं ज्ञातवन्तः। तत्र विंशतितमे पाठे भीष्म एवाभिरक्ष्यताम् इत्यस्मिन् पाठे पुनः एकं सम्भाषणमपि वयं दृष्टवन्तः। तदनुसारं तत्र कांश्चन अभ्यासमपि वयं कृतवन्तः। अत्र लोट्लकारः इति वदामश्चेत् तत्र यथा आत्मनेपदीरूपाणि भवन्ति लोट्लकारस्य, तथैव अत्रापि कर्मणि भावे प्रयोगयोः अपि लोट्लकारस्य आत्मनेपदरूपाणि एव भवन्ति। सो एवम् अधीतवन्तः। एकवारं पुनःस्मरणार्थम् अत्र लोट्लकाररूपाणि सामान्य आत्मनेपदीरूपाणि एवं भवन्ति: वन्दतां वन्देतां वन्दन्तां वन्दस्व वन्देतां वन्दध्वं वन्दै वन्दावहै वन्दामहै। तथैव कर्मणि प्रयोगे पठ्यतां पठ्येतां पठ्यन्तां पठ्यस्व पठ्येतां पठ्यध्वं पठ्यै पठ्यावहै पठ्यामहै। तथैव भावे प्रयोगे हस्यताम् इति रूपम्। अत्र षष्ठः अभ्यासः अस्ति: एतानि कर्तरिवाक्यानि यथोदाहरणं कर्मणि भावे वा परिवर्त्य वदत। भवद्भिः पाठारम्भे पठिते सम्भाषणे यानि तानि एव वाक्यानि सन्ति अत्र। अत्र प्रथमं वाक्यं वर्तते: भवन्तः भीष्मम् अभिरक्षन्तु। अत्र पुनः अभिरक्षन्तु इति लोट्लकार प्रयोगः, कर्तरिप्रयोगः। तस्य पुनः कर्मणि प्रयोगे भवद्भिः भीष्मः अभिरक्ष्यताम् इति भवति। तथैव कृपया भवान् उत्तिष्ठतु, कृपया भवता उत्थीयताम्। सो एवं भवान् त्वरया किमपि न करोतु, भवता त्वरया किमपि न क्रियताम्। सो एवं वयं वाक्यद्वयं स्वीकुर्मः, स्वीकृत्य तस्य कर्मणि प्रयोगे वाक्यं वयं रचयामः। दुःशासनः सन्निहितः भवति, वक्षेन दुःशासनेन सन्निहितेन भूयसाम्। आं, सम्यक्, अग्रे। भवन्तः स्नानुष्ठादियुक्तं शीघ्रं परिसमापयन्तु। भवद्भिः स्नानानुष्ठानादिकं शीघ्रं परिसमाप्यताम्। सम्यक्। भवन्तः आचार्यं रणक्षेत्रम् आनयन्तु। भवद्भिः आचार्यः रणक्षेत्रम् आनीयताम्। सम्यक्। भवान् अत्र भवतु, भवता अत्र भूयताम्। उत्तमम्। भवान् गत्वा कर्णं वदतु, मम पूर्वसूचनानुसारं व्यूहं स्थानं स्थापयन्तु। भवता गत्वा कर्णः उच्यताम्, मम पूर्वसूचनानुसारं व्यूहः स्थानं स्थाप्यताम्। अत्र भवता गत्वा कर्णः उद्यतां, मम पूर्वसूचनानुसारं व्यूहं स्थानं स्थाप्यताम्। व्यूहं स्थानम्। अग्रे। व्यूहं स्थानं स्थापयतु। भवन्तः अश्वान् रथान्
तदानीं सर्वान् सैनिकान् च यदा स्थानं स्थापयन्तु। भवद्भिः अश्वाः रथाः पदातयः सर्वे सैनिकाः च यथा स्थानं स्थापयन्ताम्। हरि ओम्। भवन्तः इमान् गजान् इमान् अश्वान् एतान् पदानि अवलोकताम्। भवन्तः इमे गजाः इमे अश्वाः एते पदातयः अवलोक्यन्ताम्। उत्तमम्, अग्रे। भीष्माभिरक्षितम् अस्माकं सैन्यं पर्याप्तं न भवति। भीष्माभिरक्षितेन अस्माकं सैन्यं सैन्येन पर्याप्तेन न भूयते। पुनः एकवारं वाक्यं। भीष्माभिरक्षितेन अस्माभि सैन्येन पर्याप्तं न भूयते। अस्तु, अत्र कर्तृपदं तस्य विशेषणपदं किमपि अस्ति वा? अस्माकं सैन्यम्। अस्माकम् इति विशेषणपदं वा तत्र? अस्माकं षष्ठी वा? भीष्माभिरक्षितं सैन्यं। पुनः इतोपि किमपि अस्ति वा पदम्? भीष्माभिरक्षितं सैन्यं पर्याप्तं, पर्याप्तेन। आम्, भीष्माभिरक्षितेन अस्माकं सैन्येन पर्याप्तेन न भूयते। उत्तमम्। भवन्तः सर्वे यथास्थानम् उपस्थिताः भवन्तु। भवद्भिः भवद्भिः सर्वैः यथास्थानम् उपस्थितैः भूयताम्। उत्तमम्। भीष्मः जयतु, भीष्मेन जीयताम्। उत्तमम्। भीमान् शिष्यः दुष्टद्युम्नः व्यूढां समुं पश्यतु। भीमान् भीमता शिष्येन दुष्टद्युम्नेन व्यूढा चमुः दृश्यताम्। भवान् परेषां विषये चिन्तां त्यजतु। भवता परेषां विषये चिन्तां त्यज्यतां, चिन्ता त्यज्यताम्। उत्तमम्। हरि ओम्। मम उत्तरीयं किञ्चित् उन्नयतु। मम उत्तरीयं किञ्चित् उन्नीयताम्। उत्तमम्। भवान् व्यूहपत्रं पठतु। भवता व्यूहपत्रः पठ्यताम्। उत्तमम्। भवान् जनान् गणयतु। भवता जनाः गण्यन्ताम्। भवान् समेधताम्। भवता समेध्यताम्। भवान् सावधानेन भवतु। भवता सावधानेन भूयताम्। अग्रे सप्तमः अभ्यासः। एतद् गीतम् उच्चैः पठत। अत्र प्रयुक्तानि कर्मणि भावे लोट्लकाररूपाणि जानीत च। अत्र सादरं समीयतां, वन्दना विधीयताम्। एकं कुर्मः, वयम् एकं वाक्यद्वयं पठित्वा तत्र किं किं कर्मणि भावे लोट्लकरूपाणि सन्ति इति वयं वदामः। सादरं समीयतां, वन्दना विधीयताम्, मुकुल्लेन
क्षम्यतां किं तदेव अत्र कर्मणि अथवा भावे प्रयोगरूपाणि किम् अस्ति न अत्र कर्मणि वा भावे प्रयोगपदं किम् अस्ति क्रियापदं किम् अस्ति अग्रिमवाक्यम् अग्रिमवाक्यम् अग्रिमवाक्यं पठतु एकवारम् न अत्र अत्रापि पुनः विधीयताम् इत्येव पदं क्रियापदम् अत्र सादरं समीयतां वन्दना विधीयतां श्रद्धया स्वमातृभूसमर्चना विधीयताम् अत्र सादरं समीयतां वयम् आदरभावेन वयं अत्र इदं गीतम् अस्माकं देशस्य कृते वर्तते अथवा भूमेः कृते वर्तते अतः अत्र सादरं समीयतां भूमेः आदरं दद्मः इति अर्थः तथैव वन्दना विधीयतां वन्दनां वयं दद्मः तथैव श्रद्धया स्वमातृभूसमर्चना विधीयतां तथैव श्रद्धया स्वस्य मातृभूमेः अर्चनां वयं कुर्मः इति अस्य गीतस्य अर्थः भवति सादरं समीयताम् अत्र कर्मणि लोट्लकार अस्ति वा आम् समीयताम् इति कर्मणि लोट्लकार विधीयतामपि कर्मणि आम् अस्तु धन्यवादः अस्तु आपदो भवन्तु वा विद्युतो लसन्तु वा आयुधानि भूरिशोऽपि मस्तके पतन्तु वा अत्र लोट्लकाररूप भवन्तु लसन्तु लट् लोट्लकार कर्त्री लोट्लकाररूपमस्ति एतत् कर्तरि आम् पतन्तु अपि अस्तु पतन्तु अपि धीरता न हीयतां वीरता विधीयताम् अत्र हीयतां कर्मणि लोट्लकारं विधीयतामपि निर्भयेन चेतसा पदं पुरो निधीयतां कर्मणि लोट्लकार उत्तमम् अर्थः ज्ञायते वा अत्र आपदमि विपद् अस्ति आपद् भवन्तु वा विद्युतः लसन्तु विद्युत् दट् इस् तडित लसन्तु यद्यपि आपदः भवति वा विद्युतः पतति आयुधानि भूरिशोऽपि मस्तके पतन्तु वा आयुधानि भूरिशोऽपि अर्थः भूरिषु अत्र अधिकः अधिकं तादृशमर्थः भवति अस्तु मस्तके पतन्तु वा मस्तकम् अर्थ मस्तक शिरसे यद्यपि आयुधानि मस्तके पतन्ति तथापि धीरता न हीयताम् हीयताम् अर्थः हीयतां नाशः भवतु इति अर्थः हीयताम् अस्तु अस्माकं धीरता धीरता
याः नाशनं न भवतु वीरता विधीयताम् वीरेण अस्माभिः भवनीयम् वीरता विधीयताम् निर्भयेन चेतसा निर्भयेन चेतसा वित् निर्भयेन भयं विना चेतसां चेतसा प्रयुज्य पदं पुरो निधीयताम् पदं पुरो निधीयताम् निधीयताम् अर्थः स्थापयताम् इति स्थापयताम् इति सो वयं अस्तु पदम् अग्रे वयं स्थापनीयम् अस्माभिः प्राणदायिनीयम् प्राणदायिनीयम् शक्तिमुक्तिभक्ति भक्तिदा सुधाप्रदायिनीयम् प्राणदायिनीयम् त्राणदायिनीयम् त्राणदायिनी इत्युक्ते का प्रथमं सम्पूर्णं पठतु अनन्तरम् अत्र क्रियापदं किम् अस्ति इति वदतु अनन्तरम् अर्थस्य विषये चर्चामः अस्तु त्राणदायिनीयं त्राणदायिनीयम् समापयतु अग्रिमवाक्यद्वयमपि अस्तु एतदीय वन्दने सेवनेऽभिनन्दने साभिमानमात्मने जीवनं प्रदीयताम् अत्र किं क्रियापदम् अत्र कर्मणि वा भावे वा अस्ति प्रदीयताम् अर्थः ज्ञायते वा सम्यक् न जानामि अस्तु अत्र प्राणदायिनी इयं त्राणदायिनी इयम् अदीयं नाम एषा भूमिः एषा प्राणं ददाति तथैव त्राणं ददाति त्राणं नाम रक्षणं ददाति तथैव शक्तिमुक्तिभक्तिदा शक्तिं ददाति मुक्तिं ददाति भक्तिं ददाति सुधाप्रदायिनी इयं सुधा नाम अमृतं तादृश अर्थः भवति सुधाम् अपि ददाति एतदीयवन्दने सेवने अभिनन्दने स्वाभिमानमात्मनो जीवनं प्रदीयताम् अत्र एतदीयन वन्दने अस्याः भूमेः वन्दने तथैव तस्याः सेवने अस्याः अभिनन्दने अपि स्वाभिमानम् अभिमानेन सह स्वस्य आत्मनः आत्मनः नाम स्वस्य जीवनं दीयतां वयं जीवनं दद्मः इति अस्य गीतस्य अर्थः भवति तथैव पदं हि सर्वत्र गुणैर्विधीयते इति सूक्तिरपि एका वर्तते पदं नाम अत्र ग्रेड् अथवा पोसिशन् इति वक्तुं शक्यते पदं हि सर्वत्र गुणैः विधीयते अत्र ये गुणाः अस्मासु भवन्ति तैर्गुणैः एव पदं सर्वदा भवति इत्युक्ते बेस्ड् आन् द केरेक्टरिस्टिक्स् द पोसिशन्स् आर् ग्रेड्स् विल् बि विल् बि अचीविङ्ग् द पोसिशन्स् आर् ग्रेड्स् तथा अर्थः भवति सो एवम् अस्य पाठस्य समाप्तिर्भवति अत्र भीष्म एवाभिः रक्ष्यताम् इति एतावत्पर्यन्तम् अस्मिन् पाठे लोट्लकारकर्मणि भावे प्रयोगरूपाणि वयम् अधीतवन्तः इदानीं किञ्चित् अग्रे गच्छामः दट्स् आल् फार् टुडे थेङ्क्स् फार् वाचिङ्ग् दिस् वीडियो आन्लैन् प्लीस् सब्स्क्रैब् टु दिस् चेनल् संस्कृत डाट् टुडे टु वाच् मोर् वीडियोस् लैक् दिस् Share this video with your friends and interested people or group. Make use of the comment section below the video to post any comments or feedback about this session. You can also post sample sentences using Karmani Bhave Langlakara Prayoga. And click on the like button of the video if you like this video. Thank you. Thanks for watching this video online. Let us meet in the next session. Dhanyavadaha.